ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। नत्वा फणीशं नागेशस्तनुते अर्थ प्रकाशकं मनोरमो मार्धदेहं लघु शब्देन्दु शेखरम्। श्री गुरुभ्यो नमः। परमादरणीयान् स्वामी चरणान् सश्रद्धं साष्टांगं प्रणम्य अद्य तृतीय दिवसस्य व्याख्यानम् आरभ्यते। इतः पूर्वं भट्टोजीदीक्षितैः कृतस्य मंगलश्लोकस्य पूर्वार्धभागस्य व्याख्यानं नागेशभट्टैः सम्पादितं। तत्र मुनित्रयम् इत्यत्र चतुर्थी कथं न प्रवर्तते इत्यस्य समाधानं, तदुक्ति इत्येतत् शब्दघटक तच्छब्देन कस्य कस्य परामर्शः इत्यपि आचार्यैः प्रतिपादितं। परिभाव्य शब्दस्य कः अर्थः कस्मिन् पक्षे इति सर्वम् आचार्यैः निगदितम्। अत्र इदानीं प्राचीन ग्रन्थेभ्यः भट्टोजीदीक्षित प्रणीतस्य सिद्धांत कौमुदी नामक ग्रन्थस्य किमस्ति वैशिष्ट्यम् इति द्योतयितुं नागेशभट्टैः अत्र लघु शब्देन्दु शेखरे लिख्यते। एतेन स्वग्रन्थस्य प्राचीन ग्रन्थैरगतार्थता समूलत्वञ्च ध्वनितम्। अस्याः पंक्तेः अयम् आशयः एतेन इत्युक्ते तदुक्ति शब्दघटक तच्छब्देन बुद्धिस्थानां प्राचीनाचार्याणां परामर्शे सति प्राचीनाचार्याणाम् उक्तिः व्याख्यानं तिरस्कृत्य भट्टोजीदीक्षितैः इयं सिद्धांत कौमुदी विरच्यते। अयमर्थः लभ्यते। प्राचीनानाम् आचार्याणां व्याख्यानं भट्टोजीदीक्षितैः कथं निरस्यते चेत् भाष्य विरुद्धत्वात्। प्राचीनैः स्वकीये प्रक्रिया कौमुदी काशिकादि ग्रंथेषु भाष्यानभिप्रेताः ये अर्थाः प्रतिपादिताः तेषाम् अर्थानां सिद्धांत कौमुद्यां तत्तत् प्रकरणे भट्टोजीदीक्षितैः खंडनं कृतं वर्तते। एवञ्च
भाष्याभिप्रेतः अर्थः भट्टोजिदीक्षितैः प्रतिपादितः वर्तते। अतएव प्राचीनानां भाष्य विरुद्धानां अर्थानां खंडनं सिद्धांत कौमुद्यां जातम् अस्ति इति कृत्वा प्राचीनाचार्याणां वचनस्य तिरस्कारः जातः। तिरस्कारः इत्युक्ते अस्वीकृतिः। तिरस्कार इत्युक्ते अपमानं न। कश्चन आचार्यः कांचन आचार्यान् न तिरस्करोति। प्राचीनाः आचार्याः अपि पूज्याः वर्तन्ते। तेषां व्याकरणशास्त्रस्य प्रचार प्रसारे महद् योगदानं वर्तते, महान् श्रमः वर्तते। अतः तेषाम् अपमानं भट्टोजिदीक्षितैः कृतम् अयमर्थस्तु अत्र नेष्टः। केवलं वादे वादे जायते तत्त्वबोधः इति कृत्वा प्राचीनैः सूत्राणां अर्थकथनावसरे ये भाष्यानभिप्रेताः अर्थाः प्रतिपादिताः ते अर्थाः वैयाकरणैः न स्वीकर्तव्याः इति बोधनाय एव भट्टोजिदीक्षितैः सिद्धान्तकौमुद्यां भाष्याभिप्रेताः अर्थाः प्रतिपादिताः एवञ्च भाष्यानभिप्रेताः अर्थाः अस्माभिः नैव स्वीकार्याः। अयमर्थः लभ्यते। अयमेव तिरस्कार पदार्थः। तिरस्कारो नाम भाष्यानभिप्रेतार्थस्य अस्वीकारः। तर्हि भाष्यानभिप्रेतान् अर्थान् अस्वीकृत्य भट्टोजिदीक्षितैः सिद्धांत कौमुदी विरचिता। तर्हि एतेन प्राचीन ग्रंथैः अस्य वैयाकरण सिद्धांत कौमुदी नामक ग्रंथस्य अगतार्थता सूचिता भवति। यदि प्राचीन ग्रंथेभ्यः अस्य सिद्धांत कौमुदी नामक ग्रंथस्य वैशिष्ट्यं न स्यात् तर्हि पृष्ठपेषणमेव स्यात्। तर्हि प्रेक्षावतां विदुषां सिद्धांत कौमुद्यां प्रवृत्तिः न स्यात्। अतः नागेश भट्टैः अत्र प्रतिपाद्यते प्राचीन ग्रंथेभ्यः अस्य कौमुदी ग्रंथस्य गतार्थता नास्ति। यदा तच्छब्देन मुनित्रयं परामृष्टं तदानीं अस्य वैयाकरण सिद्धांत कौमुदी ग्रंथस्य प्रामाण्यं बोधितं भवति, समूलत्वं बोधितं भवति। भट्टोजिदीक्षितैः अत्र स्वकपोलकल्पितः अर्थः सिद्धांत कौमुद्यां न प्रतिपादितो वर्तते, अपितु मुनित्रयस्य यः अर्थः अभिप्रेतो वर्तते स एव अर्थः सिद्धांत कौमुद्यां प्रतिपादितः वर्तते इति कृत्वा मुनित्रयानुमोदितत्वात् सिद्धांत कौमुद्यां प्रतिपादितस्य अर्थस्य प्रामाण्यम् अस्ति। तेन प्रामाण्यग्रहेण अस्माकं सिद्धांत कौमुद्यां सुतरां प्रवृत्तिः जायते। तर्हि तदुक्ति शब्दघटक तच्छब्देन प्राचीनाचार्याणां परामर्शकत्वे मुनित्रयस्य च परामर्शकत्वे इदं प्रयोजनद्वयं सिद्धं भवति। अतः परं मंगल श्लोके सिद्धांत कौमुद्यां
इयम् इति निर्देशः वर्तते सिद्धान्तकौमुद्याः कृते। तत्र शंका भवति, इयम् इति निर्देशः सिद्धान्तकौमुद्याः कृते संगतो न वर्तते, यतोहि इदमस्तु सन्निकर्षे इति अभियुक्त वचन प्रामाण्यात् सन्निकृष्ट पदार्थस्य कृते एव इयम् शब्दस्य प्रयोगः युज्यते। अधुना इयम् कौमुदी वैयाकरण सिद्धांत कौमुदी इदानीं सन्निकृष्टा न वर्तते। अस्याः कौमुद्याः उत्पत्त्यभावात् अयम् अभिप्रायः भट्टोजी दीक्षितैः अधुना सिद्धांत कौमुदी विरच्यते एव। सिद्धांत कौमुद्याः रचना न जाता वर्तते यावत् मंगलाचरणं भवति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। मंगलाचरणात् प्राक् मंगलाचरण संपादन काले च सिद्धांत कौमुद्याः रचना न वर्तते। सिद्धांत कौमुदी लिपिबद्धा नास्ति। तर्हि अस्याः सिद्धांत कौमुद्याः कृते इयम् इति निर्देशः न युज्यते। तर्हि इयं वैयाकरण सिद्धांत कौमुदी विरच्यते इति भट्टोजी दीक्षितेन कथं लिखितम् इति प्रश्नः। तस्य समाधानं वर्तते, पदार्थः द्विविधः। एकः बाह्य पदार्थः, अपरश्च बौद्ध पदार्थः। बौद्ध पदार्थ इत्युक्ते बुद्धिस्थः पदार्थः, बौद्ध पदार्थः। तर्हि पूर्वं पदार्थः बुद्धौ एव उपतिष्ठते, तदनन्तरं बुद्धिस्थं पदार्थं बहिः प्रकाशयितुम् अस्माभिः शब्दाः प्रयुज्यन्ते। पदार्थः बुद्धौ एव प्रथमम् उपतिष्ठते इत्यत्र किं प्रमाणम्? तर्हि शिक्षायाम् आत्मा बुद्ध्या समेत्यर्थान् मनः युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति स प्रेरयति मारुतम् मारुतस्तूरसीचरन् मंदं जनयते स्वरम् इत्युक्तम्। तर्हि वक्ता यदा शब्दान् प्रयुङ्क्ते, शब्दान् उपादत्ते, ततः प्राक् वक्तुः बुद्धौ अर्थः उपतिष्ठते। वक्ता बुद्धिस्थमेव अर्थं परान् बोधयितुम् शब्दान् उपादत्ते। अतएव परप्रतिपत्तिः शब्द प्रयोगस्य मुख्यं प्रयोजनम्। परान् अर्थं बोधयितुमेव अस्माभिः शब्दानां प्रयोगः क्रियते। अस्माकं पुरतः कश्चन जनः वर्तते, यदि तं जनं किञ्चित् बोधयितुं यदा अस्माभिः इष्यते तदानीम् अस्माभिः शब्दाः प्रयुज्यन्ते। तर्हि परेषां बोधनार्थमेव ज्ञानार्थमेव अस्माभिः शब्दानां प्रयोगः क्रियते। कम अर्थं बोधयितुं? तर्हि बुद्धिस्थम् अर्थम् एव बोधयितुम्। अस्माकं बुद्धौ यः पदार्थः वर्तते तं पदार्थमेव बोधयितुम् अस्माभिः शब्दानां प्रयोगः क्रियते। यथा
अस्माकं बुद्धौ घटपदार्थः वर्तते, तर्हि घटपदार्थं बोधयितुम् अयं घटः इति वाक्यप्रयोगः अस्माभिः क्रियते। तर्हि एतेन किमागतं? बुद्धिस्थमेव पदार्थं बोधयितुं शब्दप्रयोगः अस्माभिः क्रियते। तर्हि शब्दप्रयोगात् प्रागपि पदार्थस्य बौद्धसत्ता अस्त्येव। बौद्ध पदार्थ स्वीकारे प्रमाणं नागेश भट्टैः अग्रे सुबंत प्रकरणे एवंच सिद्धांत लघुमंजूषायां स्वातंत्र्येण बौद्ध प्रकरणं स्वयमेव वक्ष्यते। अतः वैयाकरणानां बौद्ध पदार्थः इष्ट एव। प्रायः अत्र ये ज्येष्ठाः विद्वांसः वर्तन्ते ते जानन्तः स्युः बौद्ध पदार्थ स्वीकारे एव शसशृङ्गादीनां प्रातिपदिक संज्ञा भवति। बन्ध्या सुतः अयं शब्दः वर्तते। बन्ध्या सुतः इत्यत्र विभक्तिः दृश्यते। विभक्त्यर्थं प्रातिपदिक संज्ञा अपेक्षते, यतो हि प्रातिपदिकाधिकारे एव स्वौजस इति सूत्रेण स्वादि विभक्तीनां विधानात्। यदि बौद्ध पदार्थः न स्वीक्रियते तर्हि बन्ध्यासुत पदार्थः लोके अप्रसिद्ध एव। अतः अर्थस्य अप्रसिद्धत्वात् बाह्यार्थस्य अप्रसिद्धत्वात् अर्थवत्वाभावेन शसशृङ्गस्य बन्ध्यासुतस्य खपुष्पस्य प्रातिपदिक संज्ञा न स्यात्। यतः धातु भिन्न प्रत्यय भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्द स्वरूपस्यैव अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा विधीयते। तर्हि बन्ध्यासुतादीनाम् अर्थवत्वाभावात् प्रातिपदिक संज्ञा न स्यात्। प्रातिपदिकत्वाभावे प्रातिपदिकम् उद्दिश्य जायमाना स्वादि विभक्तिरपि न स्यात्। स्वादि विभक्तेः अभावे सुबन्त तदादित्वाभावात् पदत्वं न स्यात्। एवञ्च अपदं न प्रयुञ्जीत इति भाष्यवचन रूप निषेध प्रवृत्तौ तस्य प्रयोगार्हता एव न स्यात्। किन्तु बहुधा बन्ध्यासुतः खपुष्पं कूर्मक्षीरम् इत्यादयः शब्दाः सविभक्तिकाः अस्माभिः प्रयुज्यन्ते। तेन अवश्यं बौद्ध पदार्थः अंगीकार्यः। यदि बौद्ध पदार्थः अंगीक्रियते तर्हि बन्ध्यासुतस्य यद्यपि बाह्यार्थः अप्रसिद्धः किन्तु बौद्धार्थस्तु अस्त्येव। अतः बौद्धार्थमादाय बन्ध्यासुतादीनाम् अर्थवत्वात् प्रातिपदिकत्वं भवति। ततः स्वादि विभक्तिः उत्पद्यते। तर्हि अत्र प्रकृतस्थले यद्यपि सिद्धांत कौमुद्याम् इदानीं मंगलाचरण संपादन वेलायां बाह्य सत्ता नास्ति, किन्तु बौद्ध सत्ता वर्तत एव। अतः बौद्ध सत्ता विशिष्टायाः सिद्धांत कौमुद्याः कृते इयम् इति निर्देशः वर्तते। बौद्ध सत्ता विशिष्टा सिद्धांत कौमुदीस्तु सन्निकृष्टा एव अस्ति। अतः इदमस्तु सन्निकृष्टे इति कोशवचन विरोधोऽपि नास्ति। यतो हि
बौद्ध सत्ता विशिष्टायाः सिद्धांत कौमुद्याः कृते इयम् इति निर्देशः भट्टोजि दीक्षितैः कृतो वर्तते। तदुच्यते अत्र नागेश भट्टैः भाविनोऽपि बुद्ध्याः विषयीकरणात् इयम् इति निर्देशः। भाविनोऽपि विषयः, भाविनोऽपि बुद्ध्या विषयीकरणात्, या सिद्धांत कौमुदी भाविनी वर्तते, भविष्यकाले उत्पत्स्यमाना वर्तते, तस्याः सिद्धांत कौमुद्याः बुद्ध्या विषयीकरणात् सिद्धांत कौमुद्याः कृते इयम् इति निर्देशः युज्यत एव। अर्थात सिद्धांत कौमुद्याः यद्यपि बाह्य सत्ता नास्ति तथापि बौद्ध सत्ता वर्तत एव इति कृत्वा इयम् इति निर्देशस्य असंगतिः नास्ति। अत्र सिद्धांत कौमुदी घटक, कौमुदी शब्दः कौमुदी सदृशार्थ बोधकः, कौमुदी सदृशा इयं वैयाकरण सिद्धांत कौमुदी। इयं साक्षात् कौमुदी नास्ति। कौमुदी इत्युक्ते ज्योत्स्ना, चंद्रः, चंद्रस्तु आकाशदेशे तिष्ठति। इयं सिद्धांत कौमुदीस्तु, इयं सिद्धांत कौमुदी अस्माकं हस्ते तिष्ठति, ग्रंथालये तिष्ठति। तर्हि इयं सिद्धांत कौमुदी चंद्रिका न वर्तते, अपितु चंद्रिका सदृशा वर्तते। तर्हि चंद्रिका सादृश्यम् अस्यां सिद्धांत कौमुद्यां वक्तव्यं वर्तते। यत्र सादृश्यं बोध्यते तत्र सादृश्य प्रतियोगिता वच्छेदक व्यापकी भूत धर्मेण सादृश्यं बोध्यते, सच धर्मः अनियोगी वृत्तिरपि अपेक्षते। यस्य सादृश्यं स प्रतियोगी, यत्र सादृश्यं स अनियोगी। तर्हि चंद्रस्य सादृश्यम् अस्यां सिद्धांत कौमुद्यां बोध्यते। तर्हि सादृश्यस्य प्रतियोगी भवति चंद्रः, अनियोगी भवति सिद्धांत कौमुदी। तर्हि सादृश्य प्रतियोगिता चंद्रे, प्रतियोगितावच्छेदको धर्मः चंद्रत्वं, तद्व्यापकी भूत धर्मः कः कः अस्ति? आह्लादजनकत्व रूपो धर्मः, अथ च ताप संतापकत्व, तापोपशमकत्व रूपः धर्मः, ताप निवारकत्व रूपः धर्मः, चंद्रवृत्ति धर्मः। तर्हि चंद्रस्य सादृश्यम् आह्लादजनकत्वादि धर्मेण सिद्धांत कौमुद्यां ग्राह्यं। यथा चंद्रः आह्लादं जनयति, इयं सिद्धांत कौमुदी अपि अस्माकं कृते आह्लादं जनयति। आह्लादम् इत्युक्ते आनन्दः, आनन्दं जनयति। कथं? सिद्धांत कौमुद्याः सम्यक् अभ्यासः कृतः। साहित्यादि शास्त्रे अस्माभिः कश्चन श्लोकः दृष्टः। श्लोकं दृष्ट्वा श्लोक घटकानां पदानां व्युत्पत्त्या अस्माभिः शीघ्रमेव अर्थः अवगतः। तर्हि अस्माकं
महान् आनन्दः जायते। यथा पितरौ इति शब्दः वर्तते। जगतः पितरौ वन्दे, माता च पिता च इति पितरौ, अत्र एकशेषः अस्ति। पितरौ इत्यत्र एकशेषः वर्तते इति कः ज्ञातुं प्रभवति? यः सिद्धान्तकौमुद्याः सम्यक्तया अभ्यासम् अकरोत् स एव ज्ञातुं प्रभवति। तर्हि यः सिद्धान्तकौमुद्याः सम्यक्तया अभ्यासं कृतवान् अस्ति, स पितरौ इत्यत्र एकशेषः वर्तते, तेन पितरौ इत्यस्य माता च पिता च अयम् अर्थः अस्ति इति व्युत्पत्त्या ज्ञातुं प्रभवति। तर्हि तस्य हृदये महान् आनन्दः जायते। तर्हि यथा चन्द्रः आह्लादं जनयति तद्वत् इयं वैयाकरण सिद्धांत कौमुदी अपि आह्लादं जनयति। तर्हि आह्लाद जनकत्व रूपः धर्मः प्रतियोगिनी चन्द्रे अनुयोगिन्यां सिद्धांत कौमुद्यां च वर्तते, अतः आह्लाद जनकत्वेन रूपेण सादृश्यम्। द्वितीयः धर्मः वर्तते अर्थ प्रकाशकत्वम्। चन्द्रः घटादीन् अर्थान् प्रकाशयति। यथा शरत् पूर्णिमायां यदा आकाशे प्रकृष्टः चन्द्रः उदेति तदा अस्माभिः घटादयः पदार्थाः द्रष्टुं शक्यन्ते। तर्हि घटादि पदार्थ प्रकाशकत्वं चन्द्रे अस्ति। सिद्धांत कौमुद्यामपि वैयाकरण सिद्धांत प्रकाशकत्वं वर्तते। तर्हि अर्थ प्रकाशकत्वम् अत्रापि अस्ति, सिद्धांत कौमुद्यामपि अस्ति। अर्थ प्रकाशकत्वं चन्द्रेपि वर्तते, अतः अर्थ प्रकाशकत्वेनापि रूपेण अत्र सादृश्यम्। तर्हि अधुना द्वाभ्यां धर्माभ्यां सादृश्यं चन्द्र सादृश्यं सिद्धांत कौमुदी ग्रंथे अस्ति। तृतीयः धर्मः तमो निवारकत्व रूप धर्मः, अंधकार निवारकत्व रूपः धर्मः। चन्द्रः अंधकारं निरस्यति, चन्द्रः तमः निरस्यति। इयं वैयाकरण सिद्धांत कौमुदी अपि अज्ञान रूपं तमः निरस्यति। यदा सिद्धांत कौमुद्याः अध्ययनं जायते तदा अस्माकं व्याकरण संबंधिनः ये दोषाः भवन्ति तेषां दोषानां निवारणं भवति। अतः अज्ञान रूप तमसः निवारणं अनेन सिद्धांत कौमुदी नामक ग्रंथेन क्रियते। तस्मात् अंधकार निवारकत्व रूपः धर्मः अपि अत्र अस्ति। चतुर्थः धर्मः चन्द्रे विरहि जन दुख दातृत्व रूपो धर्मः वर्तते। यः विरहि जनः भवति स चन्द्रं दृष्ट्वा दुःखम् अनुभवति। तर्हि अस्यां सिद्धांत कौमुद्यामपि दुःखदातृत्व रूपः धर्मः वर्तते। केभ्यः दुःखं ददाति? स्थूल बुद्धि युक्तेभ्यः अध्येतृभ्यः इयं सिद्धांत कौमुदी दुःखं ददाति। यस्य स्थूला बुद्धि वर्तते, सम्यक्तया न श्रमति,
सम्यक्तया सिद्धांत कौमुदीं न अभ्यस्यति तादृशेभ्यः पुरुषेभ्यः अध्येतृभ्यः यं सिद्धांत कौमुदी दुःखं ददाति स प्रक्रियामेव विस्मरति। अत्र कस्मिंश्चित् शब्दस्य साधुत्व प्रतिपादनावसरे कस्य कस्य शास्त्रस्य प्राप्तिः कस्य कस्य शास्त्रस्य प्राप्तिः नास्ति इति स निर्णेतुं नैव प्रभवति। अतः तस्य गुरूणां कक्षायां महत् दुःखं जायते। अतः स्थूल बुद्धि युक्तेभ्यः प्रमादिभ्यः अध्येतृभ्यः इयं सिद्धांत कौमुदी दुःखं ददाति। तर्हि अस्यां सिद्धांत कौमुद्यामपि दुःखदातृत्वरूपः धर्मः वर्तते इति चतुर्भिः धर्मैः सादृश्यम्। पंचमः धर्मः चंद्रे दिनकर किरण जन्य संताप निवारकत्व रूपः धर्मः वर्तते। यदा दिवसे मई मासे जून मासे वा दिनकारः उदेति तदानीं मध्याह्न काले दिनकर किरणैः महान् आतपः जायते। तर्हि आतपे यदि वयं कार्यं कुर्मः तर्हि अस्माकं शरीरे महती उष्णता जायते, महतीं उष्णताम् अनुभवामः वयम्। अतः दिनकर किरण जन्य संतापः यः वर्तते तस्य निवारणं रात्रौ यदा चंद्रः उदेति शीतलता जायते तदानीन्तनकाले भवति। तर्हि दिनकर किरण जन्यं संतापं चंद्रः निवारयति। तर्हि अत्रापि दुरूह ग्रंथाध्ययन जन्य संतापं इयं सिद्धांत कौमुदी निवारयति। ये कठिनाः ग्रंथाः वर्तन्ते तर्हि वैयाकरण सिद्धान्तान् अवगन्तुम् अवबोद्धुं ज्ञातुं यदि दुरूह ग्रंथानाम् अध्ययनम् अस्माभिः क्रियते तर्हि अस्माकं महान् संतापः जायते, महत् दुःखं जायते। तादृशं दुःखम् इयं सिद्धांत कौमुदी निवारयति। पश्यन्तु, अग्रे भवन्तः ज्ञास्यन्ति संज्ञायाः परिभाषायाः विषये द्वौ पक्षौ स्तः, कार्यकालपक्षः यथोद्देश्यपक्षः। तर्हि यदि वृद्धिसन्धिः ज्ञातव्यः वर्तते तर्हि वृद्धिसंज्ञाविधायकम् अष्टाध्याय्यां प्रथमाध्यायस्य प्रथमे पादे आदिमं सूत्रं वर्तते वृद्धिरादै। वृद्धिसन्धि विधायकं वृद्धिरेचि इति सूत्रं षष्ठाध्याये वर्तते। तर्हि प्रथमाध्यायात् षष्ठाध्याय पर्यन्तम् अध्ययने कश्चन कालः अपेक्षते। एकस्मिन् दिने प्रथमाध्यायात् आरभ्य षष्ठाध्याय पर्यन्तम् अध्ययनम् अस्माभिः कर्तुं न शक्यते। पारायणं कर्तुं शक्यते, अध्ययनं तु गुरुभ्यः कर्तुं न शक्यते। तर्हि अधुना प्रथमाध्याये वृद्धिरादैचित्यस्य अध्ययनं जातम्। शब्द साधुत्व ज्ञानार्थं प्रवृत्तः छात्रः यदा वृद्धिरादैचिति सूत्रं ज्ञातवान् पठितवान् तर्हि तस्य उपेक्षा बुद्धि जाता। मया तु शब्दानां साधुत्वम् अवगन्तुं व्याकरणशास्त्रे
प्रवृत्तं वर्तते, किन्तु वृद्धिरादैच आदैच वृद्धिसंज्ञः स्यात्। गुरुणा बोधितेन अनेन अर्थेन एकस्यापि शब्दस्य सिद्धिः न जाता, एकस्यापि शब्दस्य साधुत्वम् अस्माभिः नावगतम् इति विचिन्त्य तस्य उपेक्षा बुद्धि जाता। उपेक्षा बुद्ध्या वृद्धिरादैच इति सूत्रजन्य बोधः सम्यक्तया स न गृहीतः, अभ्यासः न कृतः। पुनः अपरेद्युः यदा गुरुचरणैः वृद्धिरेचि इति सूत्रं पाठितं तदानीं वृद्धिपदार्थः कः इति स विस्मृतवान्, न ज्ञातवान्। तर्हि पुनः पृच्छति गुरुचरणान्, कोऽयं वृद्धिपदार्थः? तर्हि प्रथमाध्यायस्य प्रथमे पादे यत् सूत्रं पाठितं वृद्धिरादै तत् सूत्रं पुनः गुरुचरणैः स्मार्यते, यत् आदै वृद्धिसंज्ञको भवति। तर्हि एतावान् श्रमः तस्य छात्रस्य जातः। अधुना अस्यां सिद्धान्तकौमुद्यां वृद्धिरादैच इति सूत्रानन्तरमेव वृद्धिरेचि इति सूत्रं वर्तते। अतः स छात्रं न विस्मरति, एकस्मिन् दिने एव वृद्धिसन्धिः तेन छात्रेण अवगन्तुं शक्यते। तर्हि दुरूह ग्रन्थाध्ययन जन्य संताप निवारकत्वम् अस्यां सिद्धांत कौमुद्यामपि वर्तते। तर्हि पंचभिः धर्मैः चंद्र सादृश्यम् अस्यां सिद्धांत कौमुद्यां वर्तते। तदर्थं नागेश भट्टैः अत्र पंक्तिः लिख्यते, सिद्धांत प्रकाशकत्वेन अतिदुरूह ग्रंथांतरेभ्यः सिद्धांत ज्ञाने जायमानस्य क्लेश रूप संतापस्य क्षामकत्वेन च कौमुदी सादृश्यम्। अत्र ग्रंथकृद्भिः उपलक्षणतया द्वाभ्यां धर्माभ्यामेव चंद्र सादृश्यं कौमुद्यां गृहीतं, किन्तु अन्य धर्मैरपि चंद्र सादृश्यं सिद्धांत कौमुद्याम् अस्माभिः ग्रहीतुं शक्यते। तर्हि एतेन किम् अस्माभिः अवगतं? वैयाकरण सिद्धांत कौमुदी शब्दे यः कौमुदी शब्दः वर्तते स कौमुदी सादृश्य रूपार्थस्य वाचकः, न तु ज्योत्सना रूपार्थस्य वाचकः। तस्य कौमुदी सादृश्यं कौमुद्याम् अर्थ प्रकाशकत्वेन अतिदुरूह ग्रंथाध्ययन जन्य संताप निवारकत्वादि रूप धर्मेण च ग्राह्यं वर्तते। इदानीम् अनेन वैयाकरण सिद्धांत कौमुदी विरच्यते इति कथनेन एकस्य अपरस्यापि प्रयोजनस्य सिद्धिः भवति। तच्च प्रयोजनं किम् इति चेत् उच्यते, मंगले अनुबंध चतुष्टयेन भाव्यम्। यतो हि प्रामाणिकानाम् आचार्याणाम् आभाणकं वर्तते संबंधश्चाधिकारी च विषयश्च प्रयोजनं विनानुबंधं ग्रंथादौ मंगलम न प्रशस्यते। अनुबंधः चतुर्विधः, विषयः, संबंधः, अधिकारी, प्रयोजनम्। एते चत्वारः अनुबंधाः वर्तन्ते। तेषाम् अनुबंधानां ज्ञानं
मंगल श्लोकेनैव कर्तव्यं, तदा एव मंगल श्लोकस्य प्राशस्त्यं बोधितं भवति। अधुना अनुबंध लक्षणं किम्? अनुबंधस्य चत्वारः अनुबंधाः वर्तन्ते इति विभागस्तु अस्माभिः ज्ञातः, किन्तु लक्षणं विना विभागः अनुपपन्नः। लक्षितस्य लक्षणं तदनन्तरं विभागः इति नियमः। तर्हि अधुना कोऽयम् अनुबन्धः? तर्हि अनुबन्धो नाम प्रवृत्ति प्रयोजक ज्ञान विषयत्वम् अनुबन्धत्वम्। प्रवृत्ति प्रयोजक ज्ञान विषयत्वम् अनुबन्धत्वम् अर्थात अनुबन्धस्य लक्षणम्। तर्हि चत्वारः अनुबन्धाः वर्तन्ते। विषयः, अधिकारी, संबंधः, प्रयोजनम्। अत्र पूर्वं कः विषयः, कः अधिकारी, कः संबंधः, किं प्रयोजनम् इति निरूप्य तत्र अनुबंध लक्षणं संघाटयिष्यते। वैयाकरण सिद्धांत कौमुदी मया विरच्यते इति कथनेन वैयाकरण सिद्धांताः अत्र विषयाः भवन्ति। वैयाकरण सिद्धांतानां विषयत्वं, तर्हि विषयः वैयाकरण सिद्धान्तः। तज्जिज्ञासु यः वैयाकरण सिद्धान्तान् ज्ञातुम् इच्छति स अस्याः सिद्धांत कौमुद्याः अधिकारी भवति। तर्हि विषयः अस्माभिः अवगतः। वैयाकरण सिद्धांत कौमुद्याः विषयः वर्तते वैयाकरण सिद्धान्तः। तज्जिज्ञासु भवति अधिकारी। संबंधः, संबंधः अधुना विषय अधिकारिणोः विषय ग्रंथ प्रयोजनयोश्च संबंधः प्रतिपादयितुं शक्यते। तर्हि यदा विषयस्य अधिकारिभिः साकं संबंधः वक्तव्यः तदानीम् उपकार्य उपकारक भावः संबंधः। उपकारकः भवति वैयाकरण सिद्धान्तः, उपकार्यः भवति वैयाकरण सिद्धान्त जिज्ञासु। तर्हि विषयस्य अधिकारिभिः सह उपकार्य उपकारक भाव संबंधः। प्रयोजनमस्ति अत्र वैयाकरण सिद्धान्त ज्ञानम् प्रयोजनमस्ति। तर्हि वैयाकरण सिद्धान्त ज्ञानेन सह संबंधः वक्तव्यश्चेत् वैयाकरण सिद्धांत कौमुद्याः प्रतिपाद्य प्रतिपादक भाव संबंधः भवति। वैयाकरण सिद्धांत ज्ञानं प्रतिपाद्यं वर्तते। प्रतिपादकः अस्ति वैयाकरण सिद्धांत कौमुदी नामक ग्रंथः। तर्हि ग्रंथस्य प्रयोजनेन साकं प्रतिपाद्य प्रतिपादक भाव संबंधः। विषयस्य अधिकारिभिः साकं उपकार्य उपकारक भाव संबंधः इति द्विधा संबंधः लब्धः। तर्हि विषयः अस्माभिः अवगतः वैयाकरण सिद्धान्तः विषयः। तज्जिज्ञासु अधिकारी। वैयाकरण सिद्धांत ज्ञानं प्रयोजनं। संबंधः उपकार्य उपकारक भावः।
प्रतिपाद्य प्रतिपादक भाव संबंधश्च एते चत्वारः अनुबन्धाः वर्तन्ते। इदानीं मंगलश्लोकेन एतेषां चतुर्णाम् अनुबन्धानां ज्ञानं कथं जायते? यतो हि ज्ञानं न स्यात् तर्हि प्रवृत्ति प्रयोजक ज्ञान विषयत्वम् अनुबंध चतुष्टये वक्तुं न शक्येत। प्रवृत्ति प्रयोजकं ज्ञानं किं? तर्हि प्रवृत्तित्वावच्छिन्नं प्रति इष्ट साधनत्व प्रकारकं ज्ञानं कृति साध्यत्व प्रकारकं ज्ञानं समुदित रूपेण कारणं भवति। यदि क्वचित् प्रवृत्तिः कर्तव्या वर्तते तर्हि इष्ट साधनत्व प्रकारकं ज्ञानं कृति साध्यत्व प्रकारकं ज्ञानम् अपेक्षते। तदानीमेव क्वचित् कस्मिंश्चिदपि कार्ये प्रवृत्तिः भवितुम् अर्हति। यदि द्वयोर्मध्ये अन्यतर ज्ञानं नास्ति चेत् प्रवृत्तिः न भवितुम् अर्हति। पश्यन्तु, यथा चन्द्रानयने प्रवृत्तिः अस्माकं न जायते। किमर्थं न जायते? इदानीं ग्रामीण क्षेत्रे विद्युतः समस्या भवति, छात्राणाम् अध्ययने महान् क्लेशः। तर्हि यदि चन्द्रम् आनीय गृहे संस्थाप्यते तर्हि रात्रौ अपि कानिचित् कार्याणि अस्माभिः कर्तुं शक्यन्ते। तदर्थं चन्द्रानयनं कर्तव्यम् इति कस्यचित् इच्छा जाता, किन्तु स चन्द्रानयने न प्रवर्तते। कथं? चन्द्रानयनं मदिष्टसाधकम् इति इष्टसाधनत्व प्रकारकं ज्ञानम् अस्ति, तथापि कृतिसाध्यत्व प्रकारकं ज्ञानं न वर्तते। चन्द्रानयनं मत्कृतिसाध्यम्। कृतिसाध्यम् इत्युक्ते श्रमसाध्यम्। चन्द्रानयनं मत्कृतिसाध्यम् इति कृतिसाध्यत्व प्रकारकं ज्ञानं नास्ति। अतः इष्टसाधनत्व प्रकारक ज्ञानस्य सत्त्वेपि कृतिसाध्यत्व प्रकारक ज्ञानस्य अभावात् चन्द्रानयने कस्यचित् पुंसः प्रवृत्तिः न जायते। एवमेव विषसंपृक्तान्न भोजने प्रवृत्तिः न जायते। कथं? विषसंपृक्तान्न भोजनं स्वश्रमेण भवन्तः कर्तुं प्रभवन्ति, अतः विषसंपृक्तान्न भोजनं मत्कृतिसाध्यम् इति ज्ञानम् अस्ति, किन्तु विषसंपृक्तान्न भोजनं मदिष्टसाधकम् इति इष्टसाधनत्व प्रकारकं ज्ञानं नास्ति। अतः विषसंपृक्तान्न भोजने न प्रवृत्तिः कृतिसाध्यत्व प्रकारक ज्ञानस्य सत्त्वेपि इष्टसाधनत्व प्रकारक ज्ञानस्य अभावात् कस्यचित् पुरुषस्य विषसंपृक्तान्न भोजने प्रवृत्तिः न भवति। इदानीं किम् अस्माभिः लब्धं? यत् प्रवृत्ति सामान्यं प्रति, प्रवृत्ति सामान्यम् इत्युक्ते प्रवृत्तित्वावच्छिन्नं प्रति इष्ट साधनत्व प्रकारक कृतिसाध्यत्व प्रकार ज्ञानयोः समुदितयोः कारणत्वं वर्तते इति अस्माभिः अवगतम्। अत एतद् धिया एव, एतत् मूलक एव वृद्धानां व्यवहारः वर्तते। प्रयोजनम् अनुदिश्य मंदोपि न प्रवर्तते। प्रयोजनं विना क्वचित् कस्यचित् अपि प्रवृत्तिः न भवति। पश्यन्तु, जलताडने कश्चन प्रवर्तते? न प्रवर्तते।
यतो हि जल हस्ते दण्डं गृहीत्वा जलताडने तडागे जलताडने कश्चन न प्रवर्तते। यतो हि जलताडनेन कस्यचित् प्रयोजनस्य सिद्धिः न भवति। अतः क्वचित् प्रवृत्त्यर्थम् आवश्यमेव प्रयोजनं वक्तव्यं। न प्रयोजनम् इति तु उपलक्षणम्, अपि तु इष्टसाधनत्व प्रकारकं ज्ञानं कृतिसाध्यत्व प्रकारकं ज्ञानम् अपेक्षते। तर्हि अधुना सिद्धांत कौमुद्यां प्रवृत्त्यर्थमपि इष्टसाधनत्व प्रकारकं ज्ञानं कृतिसाध्यत्व प्रकारकं ज्ञानम् अपेक्षते। तथा च सिद्धांत कौमुदी मदिष्ट साधिका, वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका इदं ज्ञानम् इष्ट साधनत्व प्रकारकं ज्ञानं भवति। यथा अयं घटः, इदं ज्ञानं कीदृशं? घटत्व प्रकारकं ज्ञानम्। अयं घटः इदं ज्ञानं कीदृशं वर्तते? घटत्व प्रकारकं ज्ञानम्। अयं घटः इत्यस्मिन् ज्ञाने घटत्वं प्रकारतया भासते, घटः विशेष्यतया भासते। तर्हि अयं घटः इत्यस्य ज्ञानस्य विश्लेषणं कर्तव्यं चेत् अतः ज्ञानं घटत्व प्रकारक घट विशेष्यक ज्ञानं भवति। तर्हि वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका इयं ज्ञानं कीदृशं वर्तते? वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका इयं ज्ञानम् अस्ति इष्ट साधनत्व प्रकारकं ज्ञानम्। तर्हि इष्ट साधनत्व प्रकारकं ज्ञानम् अस्ति, यतो हि व्याकरण सिद्धांत जिज्ञासूनाम् इष्टं वर्तते वैयाकरण सिद्धांत ज्ञानम्। सिद्धांत कौमुद्याः अध्ययनेन वैयाकरण सिद्धांत ज्ञानं लब्धुं शक्यते। अतः इष्टं वैयाकरण सिद्धांत कौमुद्याः अध्ययनेन इष्टं सिद्धं भवति इति कृत्वा इष्ट साधनत्व प्रकारकं ज्ञानम् अस्ति। वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका। कृति साध्यत्व प्रकारकं ज्ञानं वैयाकरण सिद्धांत कौमुदी मत् कृति साध्या इदं ज्ञानं कृति साध्यत्व प्रकारकं ज्ञानं भवति। तर्हि द्विविधं ज्ञानं लब्धं। प्रथमम् इष्ट साधनत्व प्रकारकं ज्ञानं, तादृश ज्ञानाभिलापक शब्द प्रयोगः वर्तते वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका। कृति साध्यत्व प्रकारक ज्ञानाभिलापक शब्द प्रयोगः वर्तते वैयाकरण सिद्धांत कौमुदी मत्कृति साध्या इति द्विविधं ज्ञानं जातम्। अधुना घट ज्ञानस्य विषयः भवति घटः, पट ज्ञानस्य विषयः भवति पटः, मठ ज्ञानस्य विषयः भवति मठः। छात्राः अवगच्छन्तु। घट ज्ञानस्य विषयः घटः, पट ज्ञानस्य विषयः पटः, मठ ज्ञानस्य विषयः मठः। अर्थात ज्ञाने ये पदार्थाः प्रकारतया विशेष्यतया वा भासन्ते तेषु पदार्थेषु ज्ञान विषयता तिष्ठति। विषयता त्रिविधा: प्रकारताख्य विषयता, विशेष्यताख्य विषयता, संसर्गताख्य विषयता। विषयता तिस्रः भवन्ति सामान्यतया। निर्विकल्पक ज्ञान स्थले तुरीयापि विषयता स्वीक्रियते नैयायिकैः, तत् अन्यत्। किन्तु सामान्यतया तिस्रः विषयताः भवन्ति: प्रकारताख्य विषयता, विशेष्यताख्य विषयता, संसर्गताख्य विषयता। संसर्गो नाम संबन्धः। तर्हि संबंधे संसर्गताख्य विषयता तिष्ठति। अयं घटः इत्यस्मिन् ज्ञाने प्रकारः भवति घटत्वं। प्रकार इत्युक्ते विशेषणम्। तर्हि घटत्वे प्रकारताख्य विषयता वर्तते। घटः भवति विशेष्यः, तर्हि विशेष्ये विशेष्यताख्य विषयता। घट घटत्वयोर्मध्ये यः सम्बन्धः वर्तते तस्मिन् सम्बन्धे संसर्गताख्य विषयता।
तर्हि घटत्वं जातिः अस्ति, जाति व्यक्त्योः समवाय सम्बन्धः भवति। अतः घटत्वस्य घटेन साकं कः सम्बन्धः? समवायः। तर्हि समवाये ज्ञानीया संसर्गताख्य विषयता वर्तते। इदम् अवगतम्। तर्हि अधुना वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका इति ज्ञानमस्ति। तर्हि एतद् ज्ञानीया विषयता कुत्र कुत्र अस्ति? पश्यन्तु, अत्र कः कः पदार्थः वर्तते, ज्ञाने कः कः पदार्थः भासते इति पश्यन्तु। प्रथम वैयाकरण सिद्धांत कौमुदी मत् इष्ट साधिका इति त्रयः पदार्थाः भासन्ते। तर्हि विषयः कः कः भवति? वैयाकरण सिद्धांत कौमुदी एकः विषयः ज्ञानस्य, मत् पदार्थः विषयः, एवञ्च इष्ट साधिका इष्ट साधक पदार्थः विषयः, अर्थात इष्टत्वावच्छिन्न विषयता। तर्हि अत्र वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका इति यद् ज्ञानं वर्तते, तादृश ज्ञान विषय वैयाकरण सिद्धांत कौमुदीत्वावच्छिन्ना विषयता, तत्वावच्छिन्ना विषयता, एवञ्च इष्टत्वावच्छिन्न विषयता। वैयाकरण सिद्धांत कौमुदीत्वावच्छिन्ना या विषयता वर्तते, सा विषयता विषयः भवति। इष्ट साधनत्व प्रकारक ज्ञाने किमपि पृच्छन्ति? कश्चन प्रश्नः अस्ति? इष्ट साधनत्व प्रकारक ज्ञाने या वैयाकरण सिद्धांत कौमुदित्वावच्छिन्ना विषयता वर्तते, तादृश विषयताश्रयः भवति विषयः। मत् इत्युक्ते अस्मत् पदार्थत्वावच्छिन्न विषयताश्रयः भवति अधिकारी, इष्टत्वावच्छिन्न विषयताश्रयः भवति प्रयोजनम्। यतोहि वैयाकरण सिद्धांत ज्ञानं प्रयोजनं वर्तते। तर्हि इष्ट साधनत्व प्रकारक ज्ञान विषयता कुत्र कुत्र आगता? विषये आगता, अधिकारिणी आगता, प्रयोजने आगता। तर्हि प्रवृत्ति प्रयोजक ज्ञानम्, प्रथमं प्रवृत्ति प्रयोजकं द्विविधं ज्ञानं। प्रथमं ज्ञानम् इष्ट साधनत्व प्रकारकं ज्ञानं। तर्हि प्रवृत्ति प्रयोजक ज्ञानम् इत्युक्ते इष्ट साधनत्व प्रकारकं ज्ञानं। तादृश ज्ञान विषयता वैयाकरण सिद्धांत कौमुद्याम् अस्मत् पदार्थे एवञ्च इष्ट पदार्थे। तर्हि वैयाकरण सिद्धांत कौमुदी भवति विषयः, अस्मत् पदार्थः भवति अधिकारी, इष्ट पदार्थः भवति प्रयोजनम्। तर्हि प्रवृत्ति प्रयोजक ज्ञान विषयत्वं वैयाकरण सिद्धांत कौमुद्यामपि अस्ति, अस्मत् पदार्थे अपि अस्ति, प्रयोजने अपि अस्ति। अतः प्रवृत्ति प्रयोजक ज्ञान विषयत्वं त्रिषु गतम्। तर्हि त्रयाणाम् अनुबन्धत्वं लब्धम्। अधुना प्रश्नः भवति यत् प्रवृत्ति प्रयोजक ज्ञान विषयत्वं प्रतिपाद्य प्रतिपादक भाव संबंधे उपकार्य उपकारक भाव संबंधे वा नागतम्। तर्हि संबंधस्य कथम् अनुबन्धत्वं वक्तुं शक्यते? तर्हि उच्यते अत्र ज्ञानीया विषयता संबंधे प्रकारताख्य विषयता विशेष्यताख्य विषयता वा न वर्तते, अपितु संसर्गताख्य विषयता वर्तते। यतोहि वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका यत् प्रवृत्ति इष्ट साधनत्व प्रकारकं ज्ञानमस्ति, तर्हि पदार्थयोः यदा परस्परं संबंधः भवति तदा एव शाब्दबोधः। तर्हि वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका इत्यस्मात् वाक्यात् यदा बोधः उपपाद्यः तदा वैयाकरण सिद्धांत कौमुद्याः मत् इत्युक्ते अस्मत् पदार्थेन साकं संबंधः वक्तव्यः।
तर्हि यथा देवदत्ता ग्रामं गच्छति, अत्र देवदत्त पदार्थस्य गम धातु उपस्थाप्य व्यापारेण सह संबंधः, ग्राम पदार्थस्य अम् विभक्त्यर्थ कर्मत्वेन साकं संबंधः, तस्य पुनः गम धातु उपस्थाप्य फलेन साकं संबंधः। यदा उपवर्ण्यते तदा एव शाब्दबोधः जायते। शाब्दबोधः इत्युक्ते संसर्गबोधः, अन्वयबोधः एव शाब्दबोधः। तर्हि अत्र वैयाकरण सिद्धांत कौमुद्याः अस्मत् पदार्थेन साकं शाब्दबोधोपपत्त्यर्थम् आवश्यं संबंधः वक्तव्यः। तर्हि वैयाकरण सिद्धांत कौमुद्याः अस्मत् पदार्थेन साकं उपकार्य उपकारक भाव संबंधः, तस्य संबंधस्य अभिलापकः शब्दः नास्ति, अतएव स संसर्गः। संबंध सर्वदा संसर्ग मर्यादया एव भासते। अतः यदि स शब्देन प्रतिपाद्यो भवति तर्हि तस्य संसर्गता एव व्याहन्येत। तर्हि उपकार्य उपकारक भाव संबंध निष्ठा या ज्ञानीया विषयता सा संसर्गताख्य विषयता। तर्हि संसर्गताख्य विषयताश्रयतया इष्ट साधनत्व प्रकारक ज्ञान विषयत्वम् उपकार्य उपकारक भाव संबंधे अस्ति इति कृत्वा अधुना संबंधस्यापि अनुबंधत्वं घटते। यदा इष्ट इत्युक्ते प्रयोजनं, प्रयोजनेन साकं ग्रंथस्य विषयस्य संबंधः बोध्यते, तदा वैयाकरण सिद्धांत कौमुदी इति विषयस्य इष्टेन साकं फलेन साकं संबंधः भवति, प्रतिपाद्य प्रतिपादक भाव संबंधः। तस्मिन् संबंधेपि ज्ञानीया संसर्गताख्य विषयता वर्तते। अतः संसर्गताख्य विषयता श्रयतया संबंधेपि प्रवृत्ति प्रयोजक ज्ञान विषयत्वम् अस्ति। अतः प्रवृत्ति प्रयोजक ज्ञान विषयत्वं संबंधे आगतम्। संबंधस्यापि अनुबंधत्वम्। कृति साध्यत्व प्रकार ज्ञाने संबंध उपकार्य उपकारक भाव संबंधः, प्रतिपाद्य प्रतिपादक भाव संबंधः भासते न वा इति किंचित आलोचनीयम्। अधुना कृति साध्यत्व प्रकारकं ज्ञानं भवति वैयाकरण सिद्धांत कौमुदी मत् कृति साध्या। अत्र पूर्वोक्तरीत्या वैयाकरण सिद्धांत कौमुदित्वावच्छिन्न विषयताश्रयः विषयः, अस्मत् पदार्थत्वावच्छिन्न विषयताश्रयः अधिकारी इति विषय अधिकारिणोः ज्ञान विषयत्वम् अस्ति। कृति साध्यत्व प्रकारक ज्ञाने प्रयोजन संबंधयोः ज्ञान विषयत्वं नास्ति। तर्हि कृति साध्यत्व प्रकारक ज्ञाने ज्ञान विषयत्वं द्वयोः, विषय अधिकारिणोः। इष्ट साधनत्व प्रकारक ज्ञाने ज्ञान विषयत्वं चतुर्णां, विषय प्रयोजन संबंधाधिकारिणां चतुर्णां वर्तते इति कृत्वा आहत्य विषय प्रयोजन संबंधाधिकारिणां प्रवृत्ति प्रयोजक ज्ञान विषयत्वं भवति इति कृत्वा तेषां चतुर्णामपि अनुबंधत्वं घटते। तर्हि अनुबंध लक्षणं प्रवृत्ति प्रयोजक ज्ञान विषयत्वं, तस्य समन्वयः इष्ट साधनत्व प्रकारक ज्ञानमादाय करणीयः। यतोहि कृति साध्यत्व प्रकारक ज्ञाने चतुर्णां भानं न भवति, केवलं विषयाधिकारिणोरेव कृति साध्यत्व प्रकारक ज्ञाने भानम् अस्ति। संबंध प्रयोजनयोः कृति साध्यत्व प्रकारक ज्ञाने भासमानत्वाभावात् ज्ञान विषयत्वं नास्ति। तर्हि अधुना अनुबंध चतुष्टयस्य
ज्ञानम् अस्माकं जातं तत् नागेशभट्टैः अत्र लिख्यते अनेन वैयाकरणसिद्धान्ताः विषयाः तज्ज्ञानं प्रयोजनं तज्जिज्ञासु अधिकारी इत्यादि सूचितम्। आदि शब्देन संबंधः उपकारी उपकारक भाव संबंधः प्रतिपाद्य प्रतिपादक भाव संबंधो वा। एतावदुक्त्वा एव सर्वान् विदुषः प्रणमामि, अत्रैव विरमामि च। पुनः श्वः पाठः भविष्यति। यदि छात्राणां प्रश्नः वर्तते चेत् कृपया वदन्तु। आं महोदय, प्रणामाः। हाँ, प्रणामः, वदन्तु। मम केचन प्रश्नाः सन्ति महोदय। वदन्तु वदन्तु। महोदय, विषयस्य प्रयोजनेन साकं यः सम्बन्धः सः प्रतिपाद्यप्रतिपादकसम्बन्धः उत उपकार किमुक्तं भवद्भिः महोदय, सः सम्बन्धः विषयस्य अधिकारिभिः साकं सम्बन्धः यदा वक्तव्यः तदा उपकार्य उपकारक भाव संबंधः। यदा प्रयोजनेन साकं विषयस्य संबंधः तदा प्रतिपाद्य प्रतिपादक भाव संबंधः। अवगतम्? आं महोदय, अवगतम्। अधुना पश्यन्तु भवताम् उपकारः कथं जायते। सिद्धांत कौमुदी सम्यक्तया अभ्यस्ता। अधुना विश्वभारती विश्वविद्यालये असिस्टेंट प्रोफेसर इत्यस्य नियुक्त्यर्थं भवद्भिः साक्षात्कारः दत्तः। सम्यक्तया सिद्धांत कौमुदी अभ्यस्ता वर्तते, तर्हि भवतां नियुक्तिः जाता, तर्हि भवताम् उपकारः जातो न वा? आं महोदय, सम्यक् एव। तर्हि लौकिकदृष्ट्या अपि चिन्त्यते तदा ग्रन्थाध्ययनेन नूनं भवताम् उपकारः जायते। तर्हि अधिकारिभिः साकं ग्रन्थस्य उपकार्य उपकारक भाव संबंधः। ज्ञानेन साकम् इत्युक्ते ज्ञानं प्रयोजनमस्ति वैयाकरण सिद्धांत ज्ञानं, तेन समं विषयस्य प्रतिपाद्य प्रतिपादक भाव संबंधः। वैयाकरण सिद्धान्तान् कः प्रतिपादयति? वैयाकरण सिद्धांत कौमुदी एव। आं महोदय। अवगतम्? महोदय, उपकार्य उपकारक भावे अधिकारी किम् उपकार्यः, विषयः उपकारकः। सत्यं सत्यं सत्यम्। अन्येपि छात्राः पृच्छन्तु, प्रायः मित्राः एव पृच्छन्ति। ये नूतनाः छात्राः वर्तन्ते तेषां कृते एव सरलरीत्या अस्माभिः यत्नः क्रियते बोधनाय। अतः नूतना यदि पृच्छन्ति तदा मम सन्तोषः स्यात् यत् सम्यक्तया पाठम् अवगच्छन्ति। अन्यथा सर्वेषां चित्रं तु नैव दृश्यते, अतः इतः अस्माभिः अवगन्तुं न शक्यते, सम्यक्तया तेषां बोधः जायते न वा। आचार्य प्रणामः, मम नाम शुभंकरः। हाँ, शुभंकरजी वदन्तु। अत्र भवद्भिरुक्तं यत् प्रवृत्ति नाम इष्ट साधनत्व ज्ञानमादाय एव तत्र प्रवृत्ति प्रयोजक ज्ञान विषयत्वम् इति अनुबन्धस्य लक्षणं नाम तत्र संगमनीयमस्ति। परन्तु अत्र पेरी सूर्यनारायण शास्त्री महाभागाः तत्र कृति साध्यत्व ज्ञानमादाय अपि तत्र नाम लक्षणस्य संगमनं कृतमस्ति। कृति साध्यत्व प्रकारक ज्ञानमादाय द्वयोरेव लक्षणं संघटते, विषये एवंच अधिकारिणी। पश्यन्तु, कृति साध्यत्व प्रकारक ज्ञानस्य आकारः स्वरूपं किमस्ति? वैयाकरण सिद्धांत कौमुदी मदिष्ट साधिका, वैयाकरण सिद्धांत कौमुदी मत कृति साध्या। कृति साध्यत्व प्रकारक ज्ञानस्य आकारः स्वरूपं किम्? वैयाकरण सिद्धांत कौमुदी मत पृष्ठ साधिका। हाँ, तर्हि अत्र पश्यन्तु, कः कः अस्मिन् ज्ञाने कः कः विषयः भासते? वैयाकरण सिद्धांत कौमुदी मत पदार्थः एवंच कृति साध्य कृति साधक पदार्थः एवमेव खलु।
तर्हि कृति साधकस्य अनुबन्धत्वं नास्ति खलु? न। कृत्याः अपि अनुबन्धत्वं न वर्तते। आमां। केवलं विषयस्य अधिकारिणः सम्बन्धस्य प्रयोजनस्य च अनुबन्धत्वमस्ति। तर्हि ज्ञानाभिलापकः यः शब्दप्रयोगः कृतः तस्मिन् शब्दप्रयोगे वैयाकरण सिद्धांत कौमुदी मत अनयोः पदार्थयोः अनुबन्धत्वेनाभिप्रेतयोः अनयोः पदार्थयोरेव उल्लेखः अस्ति। तर्हि यदि कृतिसाध्यत्व प्रकारक ज्ञानमादाय चिन्तयामश्चेत् विषये अधिकारिणी च प्रवृत्ति प्रयोजक ज्ञान विषयत्वं वर्तते। संबंधे प्रयोजने च प्रवृत्ति प्रयोजक ज्ञान विषयत्वं नास्ति। आम् महोदय। अवगतम्? आमामाम्। महोदय तत्र शाब्दबोधविषये तत्र सादृश्य प्रतियोगी तत् पुनः एकवारं संगमनं कुर्वन्तु महोदय। किं किं? तत् सादृश्य प्रतियोगितावच्छेदक धर्म व्यापकीभूत इति यः शाब्दबोधः उक्तः, हाँ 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 हाँ, तस्य पुनः एकवारं संगमनं कुर्वन्तु। हाँ, यत्र अधुना पश्यन्तु, यत्र सादृश्यं गृह्यते तत्र सादृश्य प्रतियोगितावच्छेदक व्यापकीभूत धर्मेण सादृश्यं गृह्यते। स धर्मः अनियोगी वृत्ति अपि स्यात्, अनियोगिनी अपि स्यात्। केवलं सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत एव न अपितु अनियोगिनी अपि सधर्मः तिष्ठेत्। पश्यन्तु, चन्द्रे रात्रि उदयन कर्तृत्वम् अस्ति न वा? अस्ति महोदय। किन्तु सिद्धांत कौमुद्यां रात्रि उदयन कर्तृत्वम् अस्ति? नास्ति, तत्र तु नास्ति। अतः अधुना सादृश्य प्रतियोगितावच्छेदक वच्छेदकीभूत व्यापकः धर्मः रात्रि उदयन कर्तृत्वमपि कथंचित् भवितुमर्हति, किन्तु स धर्मः अनियोगी वृत्ति न वर्तते। अतः तेन धर्मेण अत्र सादृश्यं न ग्राह्यं। पश्यन्तु, कश्चन नायकः चन्द्र इव मुखम्, नायिका मुखं दृष्ट्वा चन्द्र इव मुखम् इति वदति। तर्हि अधुना चन्द्र सादृश्यं मुखे अनेन वाक्येन बोधितं भवति न वा? किं पुनः एकवारं महोदय? चन्द्र इव मुखम्, अनेन वाक्येन चन्द्र सादृश्यं मुखे बोधितं भवति न वा? आं बोधितं। तर्हि तादृश वाक्यं प्रयुञ्जानस्य पुरुषस्य केन रूपेण सादृश्यम् अभिष्टम्? आह्लादजनकत्वेन रूपेण। यद्यपि सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत धर्मः अन्योपि भवितुमर्हति, रात्रि उदयन कर्तृत्व रूपो धर्मः, किन्तु नायिका मुखं रात्रौ एव उदेति इति तु नियमः नास्ति। नास्ति महोदय। अतः रात्रि उदयन कर्तृत्व रूप धर्मस्य सादृश्य प्रतियोगितावच्छेदक व्यापकत्वेपि तस्य अनियोग वृत्तित्वाभावेन तेन धर्मेण न सादृश्यम्। यत्र सादृश्यं गृह्यते तत्र सादृश्य प्रतियोगितावच्छेदक व्यापकी भूत धर्मेण सादृश्यं गृह्यते, स च धर्मः अनियोगी वृत्तिरपि स्यात्। एकत्र संघटयामः। चंद्र इव मुखम, अत्र सादृश्य प्रतियोगी वर्तते चंद्रः, सादृश्य प्रतियोगिता चंद्रे, सादृश्य प्रतियोगितावच्छेदको धर्मः चंद्रत्वं, तद्व्यापिकी भूतो धर्मः आह्लादजनकत्वम्।
आह्लादजनकत्वम् अनियोगिनी मुखेऽपि अस्ति, अतः स अनियोगी वृत्ति धर्मोऽपि जातः। अतः आह्लादजनकत्वेन रूपेण चन्द्रसादृश्यं मुखे गृह्यते। अवगतम्? आं महोदय अवगतम्। व्यापकी भूत धर्मस्य निवेशः न क्रियते तर्हि अधुना चन्द्रवृत्ति अनेके धर्माः वर्तन्ते, तेन धर्मेण अपि सादृश्यं नेतुं शक्यते। द्विकलात्मकत्वरूपः धर्मः, द्विकलात्मकत्वरूपः धर्मः। द्विकलात्मकः इन्दुः चन्द्रः भवति न वा? द्विकलात्मकः चन्द्रः भवति न वा? आं भवति महोदय। शुक्लपक्षीय द्वितीया तिथौ यः चन्द्रः उदेति स चन्द्रः द्विकलात्मकः। तर्हि अधुना सादृश्य प्रतियोगितावच्छेदको धर्मः इत्युक्ते सादृश्य प्रतियोगी वृत्ति यः धर्मः स सादृश्य प्रतियोगितावच्छेदको धर्मः। तर्हि द्विकलात्मकत्वरूपो धर्मोऽपि सादृश्य प्रतियोगितावच्छेदको भवति, तेन धर्मेण अत्र सादृश्यं न अभीष्टम्। अतः व्यापकी भूत धर्मस्य निवेशः। द्विकलात्मकत्वरूपो धर्मः चन्द्रत्व व्यापको नास्ति, स तु केवलं द्वितीयायाम् उदीयमाने चन्द्रे एव तिष्ठति। चन्द्रत्वं तु पौर्णमास्याम् उदीयमाने चन्द्रेऽपि अस्ति, किन्तु तत्र द्विकलात्मकत्वं न वर्तते, षोडशकलात्मकत्वम् अस्ति। अतः द्विकलात्मकत्वं चन्द्रत्व व्यापको धर्मः न जातः, अतः तेन धर्मेण सादृश्यं न ग्राह्यम्। आम् अवगतं महोदय। हरि ओम्। महोदय हाँ महोदय, भवद्भिः चन्द्रेण साकं यदा सिद्धान्तकौमुद्याः सादृश्यपञ्चकम् उक्तं तदा अन्तर्जालसमस्यायाः कारणात् मया प्रथमं सादृश्यं लिखितुं न अपारयम्। अहं न अपारयम् महोदय, एकवारम् उच्यते चेत् वरं भवति। अत्र आह्लादजनकत्वरूप धर्मः चन्द्रे अस्ति खलु? आं महोदय। तर्हि सिद्धान्तकौमुद्यामपि आह्लादजनकत्वरूपः धर्मः वर्तते। किंचित पदं श्रुत्वा तस्य पदस्य यदि व्युत्पत्त्या भवद्भिः अर्थः ज्ञातः तर्हि भवतां चेतसि आनन्दः जायते न वा? आं महोदय, जायते। जायते। अतः अधुना पश्यन्तु, एकं शब्दम् अहं वदामि। गाङ्गेयः वर्तते, गाङ्गेयः अयं शब्दः। गङ्गायाः अपत्यं गाङ्गेयः। अधुना तस्यापत्यम् इति सूत्रं भवद्भिः अधीतं। तस्यापत्यम् इति सूत्राधिकारे स्त्रिभ्यो ढक् इति सूत्रं वर्तते। स्त्री प्रत्ययान्तेभ्यः शब्देभ्यः अपत्यम् इत्यस्मिन् अर्थे ढक् प्रत्ययो भवति। तर्हि गाङ्गेय शब्दः भवद्भिः श्रुतः। एतत् शब्दं श्रुत्वा यदि सिद्धान्तकौमुद्याः सम्यक्तया अभ्यासः वर्तते चेत् झटिति एव गंगा संबंधी अपत्यम् अयम् अर्थबोधः जायते। जायते न वा? आं महोदय, जायते। तर्हि चेतसि आनन्दः जायते यत् गाङ्गेय पदार्थः मया अवगतः। ये वैयाकरण सिद्धांत कौमुद्याः अभ्यासं न कृतवन्तः वर्तते ते कोशं पश्यन्ति, किन्तु कोशम् अदृष्ट्वा एव भवताम् अर्थबोधः जातः, तेन आनन्दः भवतां जायते। आं महोदय, अवगतं। महोदय, पुनः अत्र सादृश्यपञ्चकेषु तत्र चतुर्थं सादृश्यमस्ति दुःखदातृत्वरूपः धर्मः। महोदय, तत्र वैयाकरणसिद्धान्तकौमुद्याः ये छात्राः नाम आचार्याणां पाठान् न शृण्वन्ति तेषां तु क्लेशः जायते। तत्र दुःखदातृत्वरूपः धर्मः सिद्धान्तकौमुद्याम् अस्ति, एतत् तु बोद्धुं शक्यते महोदय। परन्तु चन्द्रे दुःखदातृत्वरूपधर्मः कथं तत् सम्यक्तया न अवगतम्। यः विरही जनः भवति
विरही विरही जनः ज्ञायते? आमां महोदय। तर्हि यः विरही जनः भवति, नायकस्य नायिका यदि बहुकालेभ्यः न आगता वर्तते, यथा यक्षः आसीत् खलु, आं महोदय आम्। यक्षः स यदा चन्द्रम् अपश्यत् तदा तस्य दुःखं जातं। तर्हि चन्द्रं दृष्ट्वा नायिकायाः स्मरणात्, प्रेयस्याः स्मरणात् महत् दुःखं जायते विरही जनानाम्। अतः चन्द्रे विरही जन दुःखदातृत्व रूपः धर्मः अस्ति। आं महोदय, अधुना अवगतम्। अलङ्कारिकाः प्रष्टव्याः, ते इतोपि स्पष्टतया बोधयिष्यन्ति। महोदय अवगतमस्ति। तर्हि प्रश्नः समाप्तः। महोदय मम पुनः एकः प्रश्नः अस्ति, परन्तु अद्य समयः जातः एव, तदर्थम् अद्य तर्हि पृच्छामि वा अस्तु, एतत् चिन्तयामि। श्वः चिन्तयिष्यामः। अस्तु महोदय। नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकं मनोरमो मार्धदेहं लघुशब्देन्दुशेखरं। श्रीगुरुभ्यो नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्ताम् शारदां प्रणमामि।